नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो दूरे वधाय च नमो हन्त्रे च हनीगसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च पार्याय च वार्याय च नमः प्रसरणाय चोत्थरणाय च नमः आधार्याय च लाध्याय च नमः नमः गिरिण्याय च प्रपत् नमः पागुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः भूर्याय च पन्नसध्याय च नमो भगवतमानाय च भिघ्नते च नमः आख्यदते च द्रावे अंधसस्पते दरिद्धन् इमागुं रुद्रा ग्रामे अस्मिन्ननातुतम मृडानो रुद्धोतनो मयस्कधे यच्छञ्जयोश्च मनुरागजे पिता तस्यामतवरुद्धप्रणीतो मानो महान्तमुत् मानभुक्षन्तमुदमानभुक्षितमा मानो वधे प्रियामाणस्तनुवोर्धरेरिणः अन्यन्ते अस्मन्निपन्तु सेनाः परिणो रुद्रस्य हेतुर्पणक्तपरित् अवस्थिरामगवध्यस्तनुष्टमेढ्भस्तोगायतनगाय मृडगा मेढुट्टमशिवतमशिवो नः परमे वृक्षायुधन्निदाय कृत्यं वसान आचरपिनाकं विप्रदागहि यास्ते सहस्रगं हेतयोऽन्यमस्मन्निपन्तु ताः ताशामीशानो भगवत्पदाचीनामुकागृधी सहस्राणि सहस्रशो तेषागुं सहस्रयोजने वधन्वाणि तन्वसि अस्मिन् महत्यन्नवेऽन्तरिक्षे नीलग्रीवाः श्रीकण्ठाः सर्वादः क्षमाजराः ये वृक्षेषु सुस्मिञ्जदा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम्बतिरक्षय ऐलव्रता ये तीर्थानि प्रचरन्ति शिगावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वधन्वाणि तन्वसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे वर्षमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमा उर्वारुकमिव बन्धनात् ये गाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मयेकादश च मे त्रयोदश च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च
वेष्टा चत्वारिकं सच्चमेवाजश्च प्रसवश्च क्रतुश्च मूर्धा च भौवनश्च भुवनश्चाधिपतिश्च इदा देवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्ता मदानि विश्वे देवासूक्तवाच पृथिवीमातर्मामाहिगुंसेर् मधुवक्ष्यामि मधुपतिष्यामि मधुमतीं देवेभ्यो स्तम्भा देवा अवन्तु शोभायै पितरो न वदन्तु ॐ शान्तिः शान्तिः ॐ ह्रीं नमः शिवाय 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 ॐ ह्रीं नमः ॐ ह्रीं नमः शिवाय ॐ ह्रीं नमः शिवाय ॐ ह्रीं नमः शिवाय ॐ ह्रीं नमः ॐ ह्रीं नमः शिवाय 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 ॐ ह्रीं नमः ॐ ह्रीं नमः शिवाय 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 ॐ ह्रीं नमः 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 शिवाय ॐ ह्रीं नमः ॐ ह्रीं नमः शिवाय ॐ ह्रीं नमः शिवाय ॐ ह्रीं नमः शिवाय ॐ ह्रीं नमः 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 ॐ ह्रीं नमः ॐ ह्रीं नमः शिवाय ॐ ह्रीं नमः शिवाय ॐ ह्रीं नमः ॐ ह्रीं नमः शिवाय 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 ॐ ह्रीं नमः ॐ ह्रीं नमः शिवाय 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 ॐ ह्रीं नमः शिवाय